अथ कीलकस्तोत्रम् अस्य श्री कीलकमन्त्रस्य शिवर्षिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठांगत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान्मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततं जप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतां देवीं स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जप्येन सिद्ध्येत्तु सर्वमुच्चाटनादिकं समग्राण्यपि सेत्स्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वैचण्डिकायास्तु तच्च गुह्यं चकारसः समाप्नोति स पुण्येन तां यथावन्निमन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां चण्डीं जपति नित्यशः स सिद्धः स गणः सोऽथ गन्धर्वो जायते ध्रुवं न चैवापाटवन्तस्य भयं क्वापि न जायते नापमृत्युवशं याति मृते च मोक्षमाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पूर्णमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चिद्दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानिः परो मोक्षः स्तूयते सा न किञ्जनैः चण्डिका हृदयेनापि यस्मरेत् सततं नरः हृद्यं काममवाप्नोति हृदि देवी सदा वसेत् अग्रतो मुं महादेव कृतं कीलकवारणं निष्कीलं च तथा कृत्वा पठितव्यं समाहितैः इति श्रीभगवत्याः कीलकस्तोत्रं सम्पूर्णम्।